त्वाचमिदु प्रसवे अस्मिनोर् बाहुभ्याम् उष्णस्ताभ्याम् ॐ येन देवा पवित्रेण आत्मानम् पुनते सदा तेजसहस्रधारेण पुनन्तु राजापत्यम् पवित्रम् ततोऽध्यानमुखिरन्वयम् तेन ब्रह्मविदो वयम् ब्रह्मवरीमहे सते लोको भविष्यति
अन्वेश्वरमुभयतामुभयते गावान् वायुस्तवयोर्गावान् लोकस्थावरैश्वर्यम् भविष्यति इत्तेन नन्दनः सूर्यः पशुराशेत्तेनान्तदहेतम् लोकमे तस्मिन् सूर्यः स ते लोको भविष्यति सन्देश्वरमुपयतामुपयते यावान् सूर्यस्तवयोर्गावान् लोकस्थावरैश्वर्यम् भविष्यति इत्तेन नन्दनः इमो दम्पती सकलसत्परमनश्चतुर्थाशुतर्क्मिणी वासुदेवेन पुत्रपौत्रः तत्परात्परः दीर्घायुष्मन्तो धनवन्तो धान्यवन्तो पुत्रवन्तो मेधावन्तो प्रज्ञावन्तो सकलगुणमनुजालो बुद्धिम् भवन्तो महान्तो न गृह्णन्तो शीघ्रमेव कालसत्पदोष वीणा परिहारोऽस्तु भवन्तो श्रीमान्तो महान्तो न गृह्णन्तो शीघ्रमेव अपमृत्युदोषपीडा परिहारोऽस्तु ध्वन्दो श्रीमान्तो महान्तो नृह्णन्तोमानस्य शीघ्रमेव कुशदोष शुक्रदोषपीडा परिहारोऽस्तु ध्वन्दो श्रीमान्तो महान्तो नृह्णन्तोमानस्य शीघ्रमेव अखण्ड राजयो प्राप्तिरस्तु ध्वन्दो श्रीमान्तो महान्तो नृह्णन्तो शीघ्रमेव चित्रपरिश्रमायाम् दिनदिनाभिवृद्धिरस्तु ध्वन्दो श्रीमान्तो महान्तो नृह्णन्तो श्रीमानस्य शीघ्रमेव राजकीयरङ्ग प्रवेश प्राप्तिरस्तु ध्वन्दो श्रीमान्तो महान्तो नृह्णन्तोहारिणी सर्वग्रन्थिनी श्रीमुखी श्रीसर्वनाथलिङ्गरी सर्वस्त्रीपुरुषलिङ्गरी सर्वदुष्टम्बुकलिङ्गरी सर्वसत्त्वलिङ्गरी सर्वलोकलिङ्गरी वेष्टम् मे सर्वधनम् मे परमाणि स्वाहा सौख्यमेव श्रीमिमै रक्षामि नमस्करोमि मन्त्रपुष्पम् ॐ
Om Lim Bhagadam Gim Dharushtaram Mukham Padam Sambhayajpan Gile Buddhiminaja Lim Om Swaha Om Lim Bhagadam Gim Dharushtaram Mukham Padam Sambhayajpan Gile Buddhiminaja Lim Om Swaha Om Subscribe to Please like, share and subscribe to Top Telugu TV.